त्रिपञ्चाशः सर्गः सर्गं 53 पुच्छदहनम्। तस्य तद्वचनं श्रुत्वा दशग्रीवो महाबलः देशकालहितं वाक्यं भ्रातुरुत्तरमब्रवीत्। सम्यगुक्तं हि भवता दूतवध्या विगर्हिता, अवश्यन्तु वधादन्यः क्रियतामस्य निग्रहः। कपीनां किल लाङ्गूलम् इष्टं भवति भूषणं, तदस्य दीप्यतां शीघ्रं तेन दग्धेन गच्छतु। ततः पश्यन्त्विमं दीनम् अङ्गवैरूप्यकर्षितं, समित्रज्ञायतः सर्वे बान्धवास सुहृज्जनाः। आज्ञापयद्राक्षसेन्द्रः पुरं सर्वं सचत्वरं, लाङ्गूलेन प्रदीप्तेन रक्षोभिः परिणीयताम्। तस्य तद्वचनं श्रुत्वा राक्षसाः कोपकर्कशाः वेष्टयन्ति स्म लाङ्गूलं जीर्णैः कार्पासकैः पटैः। संवेष्ट्यमाने लाङ्गूले व्यवर्धत महाकपिः, शुष्कमिन्धनमासाद्य वनेष्विव हुताशनः। तैलेन परिषिच्याथ तेऽग्निं तत्राभ्यपातयन्, लाङ्गूलेन प्रदीप्तेन राक्षसांस्तानपातयत्। रोषामर्षपरीतात्मा बालसूर्यसमाननः, स भूयः सङ्गतैः क्रूरैः राक्षसैर्हरिसत्तमः। सहस्रीबालवृद्धाश्च जग्मुः प्रीता निशाचराः, निबद्धः कृतवान् वीरः तत्कालसदृशीं मतिं। कामं खलु न मे शक्ता निबद्धस्यापि राक्षसाः, चित्वा पाशान् समुत्पत्य हन्यामहमिमां पुनः। यदि भर्तृहितार्थाय चरन्तं भर्तृशासनात्, बध्नन्त्येते दुरात्मानो न तु मे निष्कृतिः कृता। सर्वेषामेव पर्याप्तो राक्षसानामहं युधि, किन्तु रामस्य प्रीत्यर्थं विषहिष्येऽहमीदृशम्। लङ्काचारयितव्या वै पुनरेव भवेदिति, रात्रौ न हि सुदृष्टा मे दुर्गकर्मविधानतः। अवश्यमेव द्रष्टव्या मया लङ्का निसाक्षये। कामं बद्धस्य मे भूयः पुच्छस्योद्दीपनेन च, पीडां कुर्वन्तु रक्षांसि न मेऽस्ति मनसः श्रमः। ततस्ते संवृताकारं सत्त्ववन्तं महाकपिं परिगृह्य ययुर्दृष्टा राक्षसाः कपिकुञ्जरं। शङ्खभेरीनिनादैश्च घोषयन्तः स्वकर्मभिः, राक्षसाः क्रूरकर्माणः चारयन्ति स्म तां पुरीम्। अन्वीयमानो रक्षोभिः ययौ सुखमरिन्दमः, हनुमांश्चारयामास राक्षसानां महापुरीम्। अथापश्यद्विमानानि विचित्राणि महाकपिः, संवृतान् भूमिभागांश्च सुविभक्तांश्च चत्वरान्। वीथीश्च गृहसम्बाधाः कपिशृङ्गाटकानि च, तथा रथ्योपरथ्याश्च तथैव गृहकान्तरान्। गृहांश्च मेघसङ्काशान् ददर्श पवनात्मजः, चत्वरेषु चतुष्केषु राजमार्गे तथैव च। घोषयन्ति कपिं सर्वे चारीक इति राक्षसाः, स्त्रीबालवृद्धा निर्जग्मुः तत्र तत्र कुतूहलात्। तं प्रदीपितलाङ्गूलं हनुमन्तं दिदृक्षवः, दीप्यमाने ततस्तस्य लाङ्गूलाग्रे हनुमतः। राक्षस्यस्ताविरूपाक्ष्यः शंसुर्देव्यास्तदप्रियम्, यस्त्वया कृतसंवादः सीते ताम्रमुखः कपिः। लाङ्गूलेन प्रदीप्तेन स एष परिणीयते, श्रुत्वा तद्वचनं क्रूरम् आत्मापहरणोपमं। वैदेही शोकसन्तप्ता हुताशनमुपागमत्, मङ्गलाभिमुखी तस्य सा तदासीन्महाकपेः। उपतस्थे विशालाक्षी प्रयता हव्यवाहनम्, यद्यस्ति पतिशुश्रूषा यद्यस्ति चरितं तपः। यदि वास्त्येकपत्नीत्वं शीतो भव हनूमतः, यदि किञ्चिदनुक्रोशः तस्य मय्यस्ति धीमतः। यदि वा भाग्यशेषो मे शीतो भव हनूमतः,
यदिमां वृत्तसम्पन्नां तत्समागमलालसां स विजानाति धर्मात्मा शीतो भव हनुमतः यदि मां तारयेदार्यः सुग्रीवः सत्यसङ्गरः अस्माद्दुःखाम्बुसंरोधात् शीतो भव हनुमतः ततस्तीक्ष्णार्चिरव्यग्रः प्रदक्षिणशिखोनलः जज्वालमृगशाभाक्ष्याः शंसन्निव शिवं कपेः हनुमज्जनकश्चापि पुच्छानलयुतोऽनिलः ववौ स्वास्थ्यकरो देव्याः प्रालेयानिलशीतलः दह्यमाने च लाङ्गूले चिन्तयामास वानरः प्रदीप्तोऽग्निरयं कस्मान् न मां दहति सर्वतः दृश्यते च महाज्वालः करोति न च मेरुजं शिशिरस्येव सम्पातो लाङ्गूलाग्रे प्रतिष्ठितः अथवा तदिदं व्यक्तं यद्दृष्टं प्लवता मया रामप्रभावादाश्चर्यं पर्वतः सरितां पतौ यदि तावत् समुद्रस्य मैनाकस्य च धीमतः रामार्थं सम्भ्रमस्तादृक् किमग्निर्न करिष्यति सीतायाश्चानृशंस्येन तेजसा राघवस्य च पितुश्च मम सख्येन न मां दहति पावकः भूयः स चिन्तयामास मुहूर्तं कपिकुञ्जरः उत्पपाताथ वेगेन ननाद च महाकपिः पुरद्वारं ततः श्रीमान् शैलशृङ्गमिवोन्नतं विभक्तरक्षसम्बाधम् आससादानिलात्मजः स भूत्वा शैलसङ्काशः क्षणेन पुनरात्मवान् ह्रस्वतां परमां प्राप्तो बन्धनान्यवशातयत् विमुक्तश्चाभवत् श्रीमान् पुनः पर्वतसन्निभः वीक्षमाणश्च ददृशे परिघं तोरणाश्रितं सतं गृह्य महाबाहुः कालाय स परिष्कृतं रक्षिणस्तान् पुनः सर्वान् सूदयामास मारुतिः स तान् निहत्वा रणचण्डविक्रमः समीक्षमाणः पुनरेव लङ्कां प्रदीप्तलाङ्गूलकृतार्चिमाली प्रकाशतादित्य इवार्चिमाली। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 53 सर्गः।